राष्ट्रीय स्वयंसेवक संघ प्रार्थना नमस्ते सदा वत्सले मतृभभूम या हिंदुभूम सुखम वर्धिह तो महामंगलेदे पतत्वेशकायो नमस्ते नमस्ते प्रभो शक्तिमन् हिन्दुराष्ट्राङ्गभूता इमे सादरन् त्वां न मामो वयं त्वदीयाय कार्याय बद्धा कटीयम् तत्पूर्तये विश्वस्य सुशीलं जगद्येन नम्रं भवेत् श्रुतञ्चैव यत्कण्टकाकीर्णमार्गं स्वयं स्वीकृतं न सुगं कारयेत् परं साधनन्नाम वीरव्रतम् तदन्तः स्फुरत्वक्षया प्रजागर्तु तीव्रा निशम् विजेत्री च नः संहताकार्यशक्तिः विधायास्य धर्मस्य परं समर्था भवत्वा शिशा ते भृशम् भारत माता की जय